नमो नमः सर्वेभ्यो। मम नाम गायत्री। अहं वैद्या अस्मि। अहं वेदशालायाः छात्रा। अहं सायन् विभागे मुम्बै नगरे वसामि। प्रथमं लॉकडाउन समये व्हाट्सएप माध्यमेन अहं वेदशालायाः संस्कृत संभाषणं वर्गं कृते ज्ञातवती। अहम् अति उत्साहेन एतत् वर्गं संयोजयामि, यतः अहमपि संस्कृत संभाषणं कर्तुम् इच्छामि। तदा प्रथमवारं मम परिचयः अर्जुन महोदयेन सह अभवत्। तदनन्तरम् अहम् एकमपि वर्गं न त्यजामि। सः अति विनम्रतायुक्तेन च उत्साहेन संस्कृतं पाठयति। अभ्यासवर्गे अपि ते अति धैर्येण पाठयति। सः छात्रस्य लघुः शङ्का अपि निवारणं करोति। सः छात्राणाम् अपि अवसरं प्रदानं करोति। अर्जुन महोदयस्य पत्नी स्नेहल भगिनी अपि अति विनम्रतायुक्तेन पाठयति। मह्यं तस्याः मधुरस्वरः अति रोचते। ते अति सरला भाषया संस्कृतं पाठयन्ति। ते अहोरात्रे संस्कृत संभाषणं वर्गे प्रवृत्ताः सन्ति। वेदशालायाः शिक्षायाः साहाय्येन अहमपि लघुः वाक्यानि वक्तुं शक्नोमि। धन्यवादः अर्जुन महोदय च स्नेहल भगिनी। वेदशालायाः अवधारणं संस्कृत भारतं समर्थ भारतं मह्यम् अति रोचते। धन्यवादः।